सर्वेभ्यो नमो नमः। मित्राणी आज आम गोटे पैसेज देखा है जोटा कि 2022 मसीहा क्लासिकल टीचर संस्कृत रे आसीथिला। अस्ति मगधदेशे चंपकवती नाम अरण्यानि तस्यां चिरात् महता स्नेहेन मृगकाकौ निवसतः। स च मृगः स्वेच्छया भ्राम्यन् हृष्टपृष्टाङ्गः केनचित् शृगालेन अवलोकितः। तं दृष्ट्वा शृगालः अचिन्तयत्, आह कथम् एतत् मांसं सुललितं भक्षयामि, भवतु विश्वासं तावत् उत्पादयामि इति आलोच्य उपसृत्य अब्रवीत्, मित्र कुशलं ते? मृगेण उक्तं, कः त्वं? स ब्रूते, क्षुद्रबुद्धिनाम जम्बूकः अहम्। अत्र अरण्ये बन्धुहीना मृतवत् निवसामि। इदानीं त्वां मित्रम् असाद्य पुनः सुबन्धुः जीवलोकं प्रविष्ट अस्मि। अधुना तव अनुचरेण मया सर्वथा भवितव्यं। मृगेण उक्तम्, एवमस्तु। ततः पश्चात् असङ्गते सवितरि भगवती मरीचिमालिनी तौ मृगस्य वासभूमिं गतौ। तत्र चम्पकवृक्षशाखायां सुबुद्धिनामा काको मृगस्य चिरमित्रं निवसति। तौ दृष्ट्वा काकः अवदत्, सखी चित्रांग, कः अयं द्वितीयः? मृगः ब्रूते, जम्बुकः अयम् अस्मात् सख्यम् इच्छन् आगतः। काकः ब्रूते, मित्र अकस्मात् आगन्तुना सह मैत्री न युक्ता। एबे क्वेश्चन देखिबा गण गण अछि। मगधदेशे स्थितायाः अरण्यान्याः नाम किमस्ति? फर्स्ट लाइन अछि चंपकवती नाम अरण्य। हृष्टपृष्टांग कः आसीत्? हृष्टपृष्टांग के थिला? मृग थिला। कः त्वम् इति केन कथितं? मृगेण एव कथितं। जेतेबेले से शृगालटा कहिछि कि कौन कुशलः बोली पचारिछि, से टाइम रे ही ये उत्तर देछि कि किए तुमे बोली। आ हृष्टपृष्टांग मृग ही थिला। तापरे सखे चित्रांग कः अयं द्वितीयः इति केन उक्तं? काकेन उक्तं। सवितरि रूप कुत्र भवति? सप्तमी विभक्तौ सवितरि इति रूपं भवति। महता शब्दे विभक्तिः अस्ति। महता अत्र तृतीया विभक्ति अस्ति। अब्रवीत् ब्री धातोः लङ् लकारस्य प्रथमपुरुषस्य एकवचने अब्रवीत् इति रूपं सिद्धिर्भवति। आगतः इत्यस्य शुद्धम् अस्ति। आङ् उपसर्गपूर्वक गम धातुः तप्रत्यये आगतः इति रूपसिद्धिर्भवति। अस्तु, धन्यवादः।